नारायणीयम चैप्टर 19। पृतोस्तु नप्ता पृथुधर्मकर्मठः प्राचीनबर्हि युवतौ शतद्रुतौ प्रचेतसो नाम सुचेतसः सुतान् अजीजनत्वत्करुणाङ्कुरानिव पितुः सिसृक्षा निरतस्य शासनात् भवत्तपस्याभिरता दशापि ते पयोनिधिं पश्चिममेत्य तत्तटे सरोवरं सन्ददृशुर्मनोहरं तदा भवत्तीर्थमिदं समागतो भवो भवत्सेवकदर्शनार्द्रतः प्रकाशमासाद्य पुरप्रचेतसाम् उपादिशद्भक्ततमस्त्वमस्तवम् स्तवं जपन्तस्तममी जलान्तरे भवन्तमासे विशितायुतं समाः भवत्सुखास्वादरसादमिष्वियान् बभूव कालो ध्रुववन्न शीघ्रता तपोभिरेषामतिमात्रवर्धिभिः स यज्ञहिंसा निरतोऽपि पावितः पितापि तेषां गृहयातनारदप्रदर्शितात्मा भवदात्मतां ययौ कृपाबलेनैव पुरप्रचेतसां प्रकाशमागापतगेन्द्रवाहनः विराजिचक्रादिवरायुधांशुभिः भुजाभिरष्टाभिरुदञ्चितद्युतिः प्रचेतसां तावदयाच्च तामपि त्वमेव कारुण्यभराद्वरा नदाः भवद्विचिन्तापि शिवाय देहिनां भवद्वसौ रुद्रनुतिश्च कामदा अवाप्य कान्तां तनयां महीरुहां तया रमध्वं दशलक्षवत्सरीं सुतोऽस्तु दक्षो ननु तत्क्षणाच्च मां प्रयास्यतेति न्यगदो मुदैवतान् ततश्च ते भूतलरोधिनस्तरून् क्रुधा दहन्तो द्रुहिणेन वारिताः द्रुमैश्च दत्तां तनयामवाप्यतां त्वदुक्तकालं सुखिनोभिरेमिरे अवाप्य दक्षं च सुतं कृताध्वराः प्रचेतसो नारदलब्धया धिया अवापुरानन्दपदं तथाविधः त्वमीशवाता लयनाथ पाहि मां नारायण अखिलगुरो भगवन् नमस्ते।